एकोनचत्वारिंशः सर्गः सीतासमाश्वासनम्। मणिं दत्त्वा ततः सीता हनुमन्तमथाब्रवीत् अभिज्ञानमभिज्ञातम् एतद् रामस्य तत्त्वतः। मणिं तु दृष्ट्वा रामो मैत्रयाणां संस्मरिष्यति। वीरो जनन्या मम च राज्ञो दशरथस्य च। स भूयस्त्वं समुत्साह चोदितो हरिसत्तम। अस्मिन् कार्यसमारम्भे प्रचिन्तय यदुत्तरम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। तस्य चिन्तयो यत्नो दुःखक्षयकरो भवेत्। स तथेति प्रतिज्ञाय मारुतिर्भीमविक्रमः शिरसा वन्द्य वैदेहीं गमनायोपचक्रमे। ज्ञात्वा सम्प्रस्थितं देवी वानरं मारुतात्मजं। बाष्पगद्गदया वाचा मैथिलीवाक्यम् अब्रवीत्। कुशलं हनुमन् ब्रूयाः सहितौ रामलक्ष्मणौ। सुग्रीवं च सहामात्यं वृद्धान् सर्वांश्च वानरान्। ब्रूयास्त्वं वानरश्रेष्ठ कुशलं धर्मसंहितं। यथा स च महाबाहुर् मां तारयति राघव। अस्माद्दुःखाम्बुसंरोधात् त्वं समाधतुमर्हसि। जीवन्तीं मां यथा रामः सम्भावयति कीर्तिमान्। तत्तथा हनुमन्वाच्यं वाचा धर्मम् अवाप्नुहि। नित्यमुत्साहयुक्ताश्च वाचः श्रुत्वा त्वयेरिताः। वर्धिष्यते दशरथेः पौरुषं मदवाप्तये। मत्सन्देशयुता वाचस्त्वत्तः श्रुत्वैव राघवः। पराक्रमविधिं वीरो विधिवत् संविधास्यति। सीताया वचनं श्रुत्वा हनुमान् मारुतात्मजः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत्। क्षिप्रम् एष्यति काकुत्स्थो हर्युक्षप्रवरैर्वृतः। यस्ते युधि विजित्यारीञ्छोकं व्यपनयिष्यति। न हि पश्यामि मत्येषु नामरेष्वसुरेषु वा। यस्तस्य क्षिपतो बाणान् स्थातुमुत्सहते ग्रतः। अप्यर्कमपि पर्जन्यम् अपि वैवस्वतं यमम्। स हि सोढुं रणे शप्तस्तव हेतोर्विशेषतः। स हि सागरपर्यन्तां महीं शासितुमर्हति। त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी। तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितं। जानकी बहुमेनेथे वचनं चेदमब्रवीत्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः। भर्तृस्नेहान्वितं वाक्यं सौहार्दादनुमानयत्। यदि वा मन्यसे वीर वसैकाहमरिन्दम। कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि। मम चैवाल्पभाग्याया सान्निध्यात्तव वानर। अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत्। गते हि हरिशार्दूल पुनरागमनाय तु प्राणानामपि सन्देहो मम स्यान्नात्र संशयः। तवादर्शनजः शोको भूयो मां परितापयेत्। दुःखपरामृष्टां दीपयन्निव वानर। अयं च वीरः सन्देहस्तिष्ठतीव ममाग्रतः। सुमहांस्त्वत्सहायेषु हर्युक्षेषु हरीश्वर। कथं नु खलु दुष्पारौ करिष्यन्ति महोदधिं। तानि हर्युक्षसैन्यानि तौ वा दशरथात्मजौ। त्रयाणाम् एव भूतानां सागरस्यास्य लङ्घने। शक्तिः स्याद्वैनतेयस्य तव वा मारुतस्य वा। एतस्मिन् कार्यनिर्योगे वीरैव दुरतिक्रमे। किं पश्यसि समाधानं त्वं हि कार्यविदाम्बरः। काममस्य त्वमेवैकः कार्यस्य परिसाधने। पर्याप्तः परवीरघ्न यशस्यस्ते फलोदयः। बलैः समग्रैर्यदि मां रावणं जित्य संयुगे। विजयी स्वपुरीं यायात् तत्तु मे तस्य यशस्करम्। शरैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः। मां नयेद्यदि काकुत्स्थस्तस्य सदृशं भवेत्। तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवेदाहवशूरस्य। तथा त्वम् उपपादय तदार्थेऽपहितं वाक्यं
सहितं हेतु संहितं निशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत्। देवी हर्युक्षसैन्यानाम् ईश्वर प्लवतां वरः सुग्रीवः सत्त्वसम्पन्न तवार्थकृतनिश्चयः सवानरसहस्राणां कोटिभिरभिसंवृतः क्षिप्रमेष्यति वैदेही राक्षसानां निबर्हणः। तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः अनसङ्कल्पसम्पाता निदेशे हरयस्थिताः येषां नोपरि नादस्तान्न तिर्यक् सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमित तेजसः असकृत्यैर्महोत्साहै ससागरधराधरा प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः नद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवर कश्चिन्नास्ति सुग्रीव सन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेष्यन्ते हि तरे जनाः तदलं परितापेन देवि शोको व्यपैतु ते एकोत्पातेन ते लङ्कां नेष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्याविवोदितौ वत्सकाशं महासत्त्वौ नृसिंहावागमिष्यतः तौ हि वीरौ नरवरौ सहितौ राम लक्ष्मणौ आगम्य नगरीं लङ्कां सायके विदमिष्यतः सगणं रावणं हत्वा राघवो रघुनन्दनः त्वामादाय परारोहे स्वपुरं प्रति यास्यति तदाश्वसिः भद्रं ते भव त्वं कालकाङ्क्षिणी न चिराद्रक्ष्यसे रामं प्रज्वलन्तमिवानलं निहते राक्षसेन्द्रेऽस्मिन् सपुत्रामात्य बान्धवे त्वं समेष्यसि रामेण शशाङ्केनैव रोहिणी क्षिप्रं त्वं देवि शोकस्य पारं यास्यसि मैथिली रावणं चैव रामेण निहतं द्रक्ष्यसे अचिरात् एवमाश्वास्य वैदेही हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीं पुनरब्रवीत् तमरिग्नं कृतात्मानं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं न गतं श्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कविमुख्यानाम् आर्ययूथान्यनेकशः स तु मर्मणि घोरेण ताडितो मन्मथेषुना न शर्म लभते रामः सिंहार्दित इव द्विपः मारुदो देवि शोकेन मा भूत्ते मनसो प्रियम् शचीवपत्या शक्रेण भर्त्रानाथवति ह्यसि रामात् विशिष्टकोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्निमारुतकल्पौ तौ भ्रातरौ तव संश्रयौ नास्मिंश्चिरं वत्स्यसि देवि देशे रक्षोगणैरद्युषिते अतिरौद्रे न ते चिरादागमनं प्रियस्य क्षमस्व मत्सङ्गमकालमात्रम् इति श्रीमद् रामायणे सुन्दरकाण्डे 39 सर्गः।